भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ओम घोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शुभं राजराजेश्वर स्वामी देवताभ्यो नमो नमः स्नानं समर्पयामि पंचामृतस्नानं समर्पयामि या फलनेर्याफलापुष्पायाश्च पुष्पणीः बृहस्पतिप्रचोदयात् ओम या फलनेर्याफलापुष्पायाश्च पुष्पणीः बृहस्पतिप्रचोदयात् मुञ्चन्त्वगुम्मसान्दरक्षै वेट्टिमञ्च स्वामिवारिनि गडगंडि।